यन्त्रविधिमध्यायम् यन्त्रं शल्यानामाहरणोपायः यन्त्रशतमेकोत्तरम् अत्र हस्तमेव प्रधानतमं यन्त्राणामवगच्छ यस्माद्हस्तादृते यन्त्राणामप्रवृत्तिरेव तदधीनत्वाद्यन्त्रकर्मणां तत्र मनःशरीराबाधकराणि शल्यानि तेषामाहरणोपायो यन्त्राणि तानि षट्प्रकाराणि तद्यथा स्वस्तिकयन्त्राणि सन्दंशयन्त्राणि कालयन्त्राणि नाडीयन्त्राणि शलाकायन्त्राणि उपयन्त्राणि चेति तत्र चतुर्विंशतिस्वस्तिकयन्त्राणि द्वे सन्दंशयन्त्रे द्वे एव तालयन्त्रे विंशतिर्नाड्यः अष्टाविंशतिशलाकाः पञ्चविंशतिरुपयन्त्राणि समाहितानि यन्त्राणि धरश्लक्ष्मुखानि च सुदृढानि सुरूपाणि सुग्रहाणि च कारयेत् तत्र स्वस्तिकयन्त्राणि अष्टादशाङ्गुलप्रमाणानि सिंहव्याघ्रवृकतरक्षपृक्षद्वीपीमार्जारश्रुगालमृग एर्वार्ककाककङ्ककुररचासभासशशघाद्युलूक चिल्लिष्येण गृध्रक्रौञ्च भृङ्गराजाञ्चलिकर्णावभञ्जननन्दीमुखमुखानि मसूराकृतिभिलैरवबद्धानि मूलेऽङ्कुशपदावृत्तपारङ्गाणि अस्थिभिदश्चल्योद्धरणार्थमुपदिश्यन्ते स निग्रहो निग्रहश्च सन्दंशौ षोडशाङ्गुलौ भवतः त्वं मांसशिरास्नायुगतशल्योद्धरणार्थमुपदिश्येते तालयन्त्रे द्वादशाङ्गुले मत्स्यतालवदेकतालद्वितालके कर्णनासानाडीशल्यानामाहरणार्थम् नाडीयन्त्राणि अनेकप्रकाराणि अनेकप्रयोजनानि एकतो मुखान्युभयतो मुखानि च तानि स्रोतोगतशल्योद्धरणार्थम् रोगदर्शनार्थम् आचूषणार्थम् क्रियासौकर्यार्थं चेति तानि स्रोतोद्वारपरिणाहानि यथा योगदीर्घाणि च तत्र भगन्धराश्रोवणवस्त्युत्तरवस्तिमूत्रवृद्धिदकोदरधूमनिरुद्धप्रकशसन्निरुद्धकुदयन्त्राण्यलाभो शृङ्गयन्त्राणि चोपरिष्टार्पक्ष्यामः शलाकायन्त्राण्यपि नानाप्रकाराणि नानाप्रयोजनानि यथा योगपरिणाहदीर्घाणि च तेषां गण्डूपदसर्पफणशरपुङ्खपडिशमुखे द्वे द्वे एषणव्यूहनचालनाहरणार्थमुपदिश्येते मसूरदलमात्रमुखे द्वे किञ्चिदानताग्रे स्रोतोगतशल्योद्धरणार्थम् षट्कार्पासकृतोष्णीषाणि प्रमार्जनक्रियासु त्रीणि दर्व्याकृतीनि खल्लमुखानि क्षारौषधप्रणिधानार्थम् त्रीण्यन्यानि जाम्बवदनानि त्रीण्यङ्कुशवदनानि षडेवाग्निकर्मस्वभिप्रेतानि नासार्बुदहरणार्थमेकम् कोलास्मितलमात्रमुखम् खल्लतीक्ष्णौष्ठम् अञ्जनार्थमेकम् कलाय परिमण्डलमुभयतो मुकुलाग्रम् मूत्रमार्ग
विशोधनार्थमेकं मालती पुष्पवृन्ताग्र प्रमाण परिमण्डलमिति उपयन्त्राण्यपि रज्जु वेणिका पट्ट चर्मान्तर्वर्कल लता वस्त्राष्ठीलाश्म उद्गर पाणिपादतलाङ्गुलि जिह्वादन्तनख मुख बालाश्व कटक शाखाष्ठीवन प्रवाहण हर्षाय स्कान्तमयानि क्षाराग्नि पेशजानि चेति एतानि देहे सर्वस्मिन् देहस्यावयवे तथा सन्धौ कोष्ठेधमन्यां च यथा योगं प्रयोजये यन्त्रकर्माणि तु निर्घातन पूरण बन्धन व्यूहन वर्तन चालन विवर्तन विवरण पीडन मार्ग विशोधन विकर्षणाहरणाच नोन्नमन विनमन भञ्जनोन्मथना चूषणैषण धारण ऋजूकरण प्रक्षालन प्रथमन प्रमार्जनानि चतुर्विंशतिः तत्र अतिस्थूलम् असारम् अतिदीर्घम् अतिह्रस्वम् अग्राहि विषमग्राहि वक्रम् शिथिलम् अत्युन्नतम् मृदुकीलम् मृदुमुखम् मृदुपाशम् इति द्वादशयन्त्रदोषाः एतैर्दोषैर्विनिर्मुक्तम् यन्त्रमष्टादशाङ्गुलम् प्रशस्तम् विषजाज्ञेयम् तद्धि कर्म सुयोजये दृश्यम् सिंहमुखाद्येस्तु गूढम् कङ्कमुखादिभिः निर्हरेत शनैः शल्यम् शास्त्रयुक्तिमपेक्षया।